अस्मद्गुरुभ्यो नमः। अस्मत्परमगुरुभ्यो नमः। अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। श्लोकताना घनश्याम यस्सर्वज्ञः सर्वविद्यस्येषमहिमा भुवि तन्नमामि घनश्यामं शरणात् परतः परम्। ऐतरेयोपनिषदि पंचमः खण्डः। तत्र आत्मस्वरूपनिर्धारणं विषयः। प्रश्नः आयाति, कोऽयमात्मा? अयमात्मा इत्युक्तम्। अयम् इति चेत् समीपतरवर्ति, समीपे विद्यमानः। अयम् आत्मा इति चेत् अयम् उपास्यमानः आत्मा। यं वयम् उपास्महे सः आत्मा कः? सः आत्मा तस्य स्वरूपं किं? सः कतरः इति पृच्छति। सः आत्मा किं करोति? तस्य प्रेरणया एव वयं रूपं पश्यामः। येन अयं जीवः, अयमिति चेत् अहं रूपं पश्यामि। येन रूपं पश्यति, येन शब्दं शृणोति, येन वाचं व्याहरति, तत्तादृशः उपास्यमानः अयमात्मा कः इति प्रश्नः। तत्तादृशस्य प्रश्नस्य भावमेव सुबोधिन्यां स्पष्टयन्ति। आत्मैवास्य सर्वस्य देव मनुष्यादिप्राणिवर्गस्य स्रष्टा स एव अनुप्रविष्टः। सः परमात्मा पुरुषोत्तमः एव सम्पूर्णस्य प्रपञ्चस्य स्रष्टा। तत्तु पूर्वं निगदितम्। पृथिव्यप्तेजो वायुवात्मना विद्यमानं यत् जगद्वर्तते, स्थावरजङ्गमरूपञ्च जगत् यत् परिदृश्यमानं वर्तते, तस्य स्रष्टा तु सः परमात्मा। स्थावरजङ्गममित्युक्तत्वात् जङ्गमरूपेण प्राणिवर्गः, स्थावररूपेण पर्वतादयः, तरुगुल्मादयः, वृक्षादयः, पाषाणादयः। अतः तादृशस्य अस्य प्रपञ्चस्य इत्यर्थः। सर्वस्य देवमनुष्यादिरूपेण विद्यमानस्य, देवमनुष्य तिर्यक् इत्यादिरूपेण विद्यमानः, एवं स्थावररूपेण विद्यमानः, एवं प्राणिवर्गरूपेण परिदृश्यमानः। देवमनुष्यादिप्राणिवर्गस्य स्रष्टा सर्जनं करोति। केवलं सृष्ट्वा न परित्यजति, स्वयम् अन्तः प्रविशति तस्य नियमनार्थम्। अस्य उपनेत्रस्य नियमनं यथा भवितव्यं तथैव करोति परमपुरुषः अत्र अन्तः प्रविष्टः सन्। अस्मास्वपि अन्तः प्रविष्टः सन् अस्माकं सञ्चालनं करोति। अतः स एव अनुप्रविष्टः, स एव एवम् अनुप्रविष्टः। तमविदुषां गर्भजन्मादिक्लेशः विदुषाञ्च निःश्रेयसं। ये परं येनम् अन्तर्यामिणं परमात्मानम् आत्मानं प्रज्ञारूपेण विद्यमानं जगत्सृष्टारं जानन्ति ते विद्वांसः। आत्मतत्त्वं ये जानन्ति ते विद्वांसः। तेषां कृते निःश्रेयसं मोक्षः। ये परम एतत् तत्त्वं न जानन्ति
प्राणिवर्गोऽपि वर्तते, अविवेकी न जानाति। मनुष्यवर्गे अपि सर्वे किं जानन्ति वा? न जानन्ति। कम् अन्तर्यामिणं परमपुरुषं, परमपुरुषादेव इदं निखिलं सृष्टं, स एव अस्य नियमयति, स एव अस्य अन्तं कारयति, स एव अन्तः प्रविष्टः सन् तं तत्तत् कर्मानुगुणम् अग्रे नयति इत्याकारकं रहस्यमपि ये न जानन्ति ते अविद्वांसः। नाम आत्मतत्त्वज्ञानिनः न इत्यर्थः। अज्ञानिनः, अविद्वांसः, तेषां कृते किं भवति? वारं वारम् अस्मिन् प्रपञ्चे सृष्टिः, नाम चक्रवत् एते आगच्छन्तः एव भवन्ति, गच्छन्तः एव भवन्ति, पुनः पुनः प्राप्नुवन्ति। यदा जानन्ति आत्मतत्त्वं ततः अनन्तरं एते विद्वांसः, विदुषां कृते तु निश्रेयसं मोक्षः। अतः स्पष्टयति तमविदुषां गर्भजन्मादिक्लेशः। पुनरपि जननं पुनरपि मरणं पुनरपि जननी जठरे शयनम् इत्याकारकः क्लेशः। विदुषां तु निश्रेयसं मोक्षः इति तु पूर्वमेव उक्तं भणितं चतुर्षु खण्डेषु इदमेव साररूपेण उपपादितम् इति प्रदर्श्य अग्रे वक्ति अथ तस्य आत्मनः यः आत्मा स्रष्टा वर्तते, यः आत्मा नियमनं करोति, अन्तर्यामी वर्तते, यञ्च आत्मानं ज्ञात्वा मुक्ताः भवन्ति, तत्तादृशः आत्मा यो वर्तते तस्य स्वरूपं किं? कोऽयमात्मा? अयमात्मा कः? कतरः? नाम कतरो नाम किं स्वरूपः? तस्य आत्मनः स्वरूपं वक्तुमुपक्रमते। सः आत्मा कः इति न जानाति वा? येन त्वं शृणोति, येन त्वं शब्दं व्याहरति, येन त्वं गन्धान् आजिघ्रति, स एव सः आत्मा, तदेव तस्य स्वरूपम्। अत एव सः अन्तर्यामिरूपेण नियमनकर्तृरूपेण अत्र भवति। सः आदिशति, सः नियमयति, सः योजयति, तदानीमेव अहं गन्धानाम् आघ्राणं कर्तुं शक्नोमि। अन्यथा अत्यन्तं सुवासितं वस्तु पार्श्वे अस्ति चेदपि अहं तस्य गन्धम् आघ्रातुं न शक्नोमि। शीतबाधया पीडितो भवामि, सर्वेपि आघ्राणं स्वीकुर्वन्ति, अहं तु तदाघ्रातुं शक्तो न भवामि, अहं तु दौर्भाग्यवान् भवामि। वदामि मत्कृते तु तत्तादृशस्य गन्धस्य आघ्राणे भाग्यं नास्ति। कुतः? कर्मगत्या अहं शीतबाधया पीडितः। अतः यदा भगवान् तत्पीडया मां मुक्तं करोति तदानीमेव तद्गन्धम् अहम् आघ्रातुं प्रभवामि। अतः तस्यापि नियमनं स एव अन्तः स्थित्वा अस्मत्कृते करोति। अतः तस्य प्रत्युत्तररूपेण वदति, येन गन्धान् आजिघ्रति स एव सः, येन शब्दं व्याहरति स एव सः। कतरः सः इत्यस्य कृते उत्तरं तस्य आत्मनः स्वरूपं वक्तुम् उपक्रमते। कथम् उपक्रमते? विचारमुखेन। सः आत्मा कतरः इति त्वमेव विचारं करोतु। कथं विचारं करोतु? अहं यस्मात् व्याहरामि स एव, अहं यस्मात् गन्धान् आजिघ्रामि स एव, अहं यस्य कारणेन, यस्य प्रेरणया, यस्य अनुग्रहेण, यस्य कर्म यस्य आधारेण अहं पश्यामि स एव। अतः विचारमुखेन तत्प्रश्नस्य कृते उत्तरं यच्छति। विचारमुखेन विनिर्णयम् आत्मविदाम् अनुवदन्ती श्रुतिः। आत्मविदां कृते श्रुतिः
अनुवदति नाम विचारमनुसृत्य वदति। यदपि तत्त्वं साक्षात् प्रतिपादयामः बोधाय न कल्पते, विचारमुखेन नोदयामः तदानीं तदवगतं भवति। अच्छा, ये है ही प्रश्न आपका, तो आप इस विषय में ऐसा विचार करो, तो ऐसा विचार करो, ऐसा विचार का मार्ग दिखा दिया तो विचार करेगा, तदानीं तस्य प्रश्नस्य उत्तरं स्वयं प्राप्तुं शक्नोति, तदानीं स च विषयः स्फुटः भवति। अतः विचारमुखेन विनिर्णयम् आत्मविदां श्रुतिः एव अनुवदन्ति। अनुवदन्ति श्रुतिः अधुना किमिति येन वा रूपं पश्यति, येन वा शब्दं शृणोति, येन वा गन्धं जिघ्रते, येन वा वाचं व्याकरोति, येन वा स्वादु च अस्वादु च विजानाति, यदेतद् हृदयं हृदयरूपेण तद्भवति, तत्र मनोरूपेण तद्भवति, तत्र मनः तदेव खलु प्रेरयति, तेनैव पश्यति, तेनैव आजिघ्रति। नाम मनसः अपि प्रेरणां सः परमात्मा करोति, अतः मनः इन्द्रियेण सह संयुक्तं भूत्वा इन्द्रियं प्रेरयति, तत्र इन्द्रियं गन्धानां विषयाणां च ग्रहणं करोति इति खलु क्रमः। आत्मा मनसा संयुज्यते, मन इन्द्रियेण इन्द्रियमर्थेन, अतः प्रत्यक्षम् आत्मा मनसा संयुज्यते, मनः इन्द्रियेण इन्द्रियम् अर्थेन। अर्थात् तद्वारा एव उत्तरं, तद्वारा एव उत्तरं। चिन्तयति भवान् मनः करोति, तत्पूर्वं तु चिन्तयति भवान् मदीयं चक्षुः पश्यति, न चक्षुः पश्यति, न मनः पश्यति, नापि च जीवः पश्यति, अपि तु जीवान्तर्यामी सः परमपुरुषः येनं यथा पश्येत् तथा करोति। अतः तस्यैव प्रेरणया जीवः, जीवस्य प्रेरणया मनः, मनसः योजनेन इन्द्रियम्, इन्द्रियञ्च तत्र संयुक्तं भूत्वा तस्य विषयस्य साक्षात्कारं कारयति। अतः इन्द्रियं विषयं स्पृष्ट्वा अस्मत्कृते वस्तु साक्षात्कारं कारयति, प्राप्य प्रकाशकारी, तं प्राप्य अस्मत्कृते प्रकाशं कारयति विषयाणाम्। अतः अन्ततो गत्वा तत् स्पष्टयितुं वक्ति, केवलकर्मसु श्रेयः पश्यन्तः श्रेयः कामाः आत्मोपासने प्रवृत्ताः। केवलकर्मसु कर्म कुर्मः चेत् अस्मत्कृते श्रेयो भवति। किं कर्मः? नित्यनैमित्तिकप्रायश्चित्तकाम्यकर्मादिकं एतत् कर्म कुर्वन्ति। सम्यक् कर्म करोति चेत् सः सदाचारसम्पन्नः, सः फलं पश्यति, ऐहिकमपि फलं पश्यति, आमुष्मिकमपि पश्यति। ऐहिकं तु अत्रैव प्राप्तं भवति। कामनायज्ञं कारीयागं करोति, वृष्टिरायाति। धनकनकादिसम्पादनार्थम् ऐश्वर्ययागादिकं करोति, तत् प्राप्नोति। राजा ऐश्वर्यकामः, भूतिकामः, वायुव्यग्श्वेतमालभेत भूतिकामः, वायुव्ययागं करोति, वेगेन वायुवत् ऐश्वर्यं प्राप्नोति, ऐहिकं फलम्। एवमेव स्वर्गकामः, अग्निहोत्रं जुहुयात् स्वर्गकामः, दर्शपूर्णमासाभ्यां यजेत, वेदोक्तं वाक्यम्। अतः नित्यनैमित्तिकादिकं कुर्वन् दर्शपूर्णमासं करोति, तेन अपूर्वं प्राप्नोति,
प्राप्य शरीरवियोगानन्तरं स्वर्गं प्राप्नोति। कर्म करोति चेत् फलं प्राप्नोति। केवलकर्मसु श्रेयः पश्यन्तः के एते जनाः पूर्वमीमांसकाः वयमेव श्रेयःकामाः। ततः एतदेव फलं वा न अपरमपि अस्ति। किमस्ति? नित्यं फलं वर्तते। यतोहि एतत् कर्म कुर्मः फलं प्राप्नुमः क्षीणे पुण्ये मर्त्यलोकं विशन्ति। तर्हि नित्यसुखं किमपि अस्ति वा? अस्ति। कुत्र प्रोक्तम्? उपनिषत्सु उपपादितं वेदस्य अन्तभागे आपाततः जानाति। ओहो एतादृशनित्यफलप्राप्त्यर्थं किं कर्तव्यम्? उपासनादिकं कर्तव्यम्। अतः जानाति आत्मोपासने प्रवृत्ताः। किमर्थं? नित्यफलप्राप्त्यर्थं, अमृतत्वप्राप्त्यर्थं, मोक्षप्राप्त्यर्थं आत्मोपासने प्रवृत्ताः। मिथः विचारेण परस्परं विचारं कुर्वन्तः। आत्मस्वरूपं किम् इति कश्चित् पृच्छति। आत्मस्वरूपं किमिति तु विचारं करोतु। विचारद्वारा एव अस्मत्कृते तत्स्वरूपम् अवगतं भवति। तदेव श्रुतिरपि उपपादयति। किमिति? तदेव उक्तवत्र पश्यन्तु। येन वा रूपं पश्यति सः आत्मा। आत्मस्वरूपं निश्चिन्वन्तो विचारमिमम् अकुर्वन्। किमिति? कोऽयमात्मा, कतरः सः, आत्मोपासनात् नान्यत् श्रेयः। अयमात्मा कः? आत्मोपासनं विना अस्मत्कृते नित्यसुखावाप्तिः न भवति। स च आत्मा कः तर्हि? कतरः सयम् इति तद्विचारे परस्परं मिथः नोदनं कुर्वन्तः, विचारस्य उपक्रमणं कुर्वन्तः आरम्भं कुर्वन्ति। कोऽयमात्मा? ननु अनुदिनम् अनुभूयते सर्वैः इह अहम् इत्यात्मा। अनुदिनं सुबोधिनी एव विस्तृतरूपेण अनुदिनं तत्र आक्षेपस्य एकस्य अवकाशः, अतः तद् दर्शयति। अनुदिनं सर्वैरपि अनुभूयते। किमिति? अहम् आत्मा इति, सः आत्मा इति, एषः आत्मा इति सर्वैः एव अहम् अहम् इति आत्मा अनुभूयते, सत्यम् अनुभूयते। न तेन तस्य विनिर्णयः। शरीरमिदं यो व्याप्नोति चेत् व्याप्नोति चेत् अयं तेन हि आत्मना भाव्यम्। न तेन तस्य विनिर्णयः। तेन अहम् अहम् इति आत्मा भवति, तेन विनिर्णयो न भवति। अयमेव आत्मा एतस्य आत्मनः परस्तादेव पश्यति, एतस्य आत्मनः परस्तादेव शृणोति इत्येवं रूपेणापि स्पष्टं न भवति। यतोहि अहम् एतदेव श्रोतव्यमिति चिन्तयामि, परन्तु मत्कृते अन्यत् श्रवणं भवति। मया तु इदानीं बहिः मध्ये मार्गे गच्छामि चेत् मया एतदेव द्रष्टव्यमिति विनिश्चित्य गच्छामि, परन्तु मत्कृते तस्य दर्शनं न भवति, अन्यत् किमपि दर्शनं भवति। मदीयप्रारब्धानुगुणं मत्कृते भवति। इतः बहिर्गच्छामि चेत् मत्कृते यानं सिद्धं भवेत् इति विचिन्त्य गच्छामि, परन्तु यानं न भवति। किं स्यात् तत्र? अन्यत् किमपि बलिवर्धस्य यानं वा अन्यत् किमपि वा स्यात्, परन्तु मया यथा चिन्त्यते तथा तु न भवति। अतः मदधीनं दर्शनं नास्ति। मया चिन्तितरीत्या आत्मदृष्ट्या मदीयक्रमेण अहं किमपि द्रष्टुं न शक्नोमि। मङ्गलं द्रष्टव्यमिति चिन्तयामि, परन्तु मत्कृते अमङ्गलस्यैव दर्शनं भवति। कदाचित् मदीयं चिन्तनम् एतदेव भवेदिति अहं चिन्तयामि, परन्तु एवं तु चिन्तनं न भवति। मदीयकर्मानुगुणं वर्गे स्थित्वापि वर्गविषयं न श्रोतुं शक्नोमि, अन्यत्र मनः गच्छति। मत्प्रारब्धानुगुणं तद्भवति। अतः अहं तत्र
दर्शनकर्ता नास्मि, मदपेक्षया अन्यः कश्चित् वर्तते। यथा अहम् इन्द्रियमेव इति ज्ञातवान्, इन्द्रियं तु न, अपि तु मनः तं प्रेरयति, मनः इति चिन्तितवान्, मनः न, अपि तु आत्मा जीवः, जीवः इति चिन्तयामि, परन्तु जीवोऽपि न, जीवस्यापि प्रेरकः अपरः वर्तते। येनं जीवमपि कश्चित् सञ्चालयति, जीवस्य कर्मानुगुणं सः आत्मा अन्तर्यामिरूपेण विद्यमानः एनं तत्र तत्र योजयति, अतः तदेव द्रष्टुं शक्नोति। अतः विचारद्वारा एव एतत् शक्यम्। अतः स्पष्टयति सत्यं तेन तस्य विनिर्णयः शरीरमिदं यो व्याप्नोति चेत् यं तेन हि आत्मना भाव्यम्। इह अन्तः प्राणः एतत् शरीरे यः भवति स एव आत्मा इति ज्ञातव्यम्। एतत् शरीरे अस्मिन् जन्मनि अहमस्मि, आगामि जन्मनि एतत् शरीरे अन्यः कश्चित् स्यात्। अतः अपरं जन्मनि एतस्य कृते एतत् शरीरं न भवति, अन्यत् किमपि शरीरं भवति, तदानीं सः आत्मा भवति। एतस्मिन् जन्मनि भवत्कृते एतत् शरीरम् आत्मा इति चेत् भवान् एतदेव वदति, आगामि जन्मनि तत्कृते अपरं शरीरं, तदानीं तदेव तमेव भवान् आत्मा इत्येवं रूपेण चिन्तयति। अतः अहम् इत्येवं रूपेण यं शरीरं प्रदर्श्य वयम् आत्मा इति भावयामः, एषः आत्मा न, यतोहि एतस्य कृते एतदपि परिवर्तितमेव भवति, एतदीय कर्मानुगुणमपि इदं शरीरमपि भिन्नं भिन्नमेव भवति। अतः शरीरं तु नास्ति, अतः चेत् आत्मना भाव्यम्। इह अन्तः प्राणः करणं चक्षुरादि द्रष्टा च विज्ञानमयः सन्निहितः, तेष्वेषु कोऽयम् अथ अन्य एव कश्चित् सन्निधत्ते तद्भवति विचारः। एतस्मिन् शरीरे अन्तःकरणं वर्तते, करणानि वर्तन्ते, इन्द्रियाणि वर्तन्ते, कर्मेन्द्रियाणि वर्तन्ते, ज्ञानेन्द्रियाणि वर्तन्ते, अन्तःकरणरूपेण मनः अस्ति, बुद्धिः अस्ति, चित्तं वर्तते, अयं जीवः अस्ति, इदं शरीरं हृदयं वर्तते। एतेषां मध्ये कः आत्मा? जीवस्यापि कश्चन अन्तर्यामी वर्तते। एतेषां मध्ये कः आत्मा इति विचार विज्ञानमयः सन्निहितः, विज्ञानमयः इति जीवः, सोऽपि सन्निहितः। तेषु एतेषु अन्तः शरीरे विद्यमानेषु अयं कः? एतद्विना अन्य एव कश्चिदस्ति वा? विज्ञानमयं विना अन्यः कः? प्रज्ञात्मा, परमात्मा। अतः एतद्विना अन्येव कश्चिदस्ति वा? कश्चित् सन्निधत्ते, कश्चित् अत्र सन्निधत्ते, स एव पश्यति, स एव शृणोति इति विचारस्य आरम्भः। तद्भवति विचारः। वयमुपास्महे सामीप्याद् वर्तमानप्रयोगः। वयम् उपास्महे, उपासनं कुर्महे। सामीप्य, अतिसमीपे अस्ति खलु, वयम् एतस्य उपासनं कुर्मः। उपासितुं प्रवृत्ताः स्मः, वयं तु उपासनं कर्तुं प्रवृत्ताः। सः आत्मा कः? किं बुद्धिः उत जीवः अथवा मनः अथवा इमानि इन्द्रियाणि? अन्यः कः स्यात् एतद्विनापि इति प्रश्नः, विचारः, तस्य आरम्भः। विचार्य अथैनं विनिर्णयमकुर्वन्। विचार करो सभी, आप अपने अपने चिंता कीजिए, सोच कीजिए, विचार कीजिए। तो विचार कर लिए नहीं, अभी ये तो ऐसा बोल सकते हैं क्या? ये न पश्यामः, ये न शृणुमः, ये न गन्धानाम् आजिघ्रणं कुर्मः, सः आत्मा। यः पश्यति शृणोति जिघ्रति। कहा? यः पश्यति सः आत्मा, यः जिघ्रति सः आत्मा, यः शृणोति सः आत्मा। सोऽयं द्रष्टा श्रोता घ्राता विज्ञानात्मा जीवः।
सुख दुःख शतसमाकुलः नोपास्यः आत्मा भवितुमर्हति। येन वयं पश्यामः आत्मना अहं पश्यामि इति वदामि, अहं शृणोमि इति वदामि, तदानीं तु मत्कृते विज्ञानमयः अपि मनसि आयाति, नाम जीवः अपि आयाति। अयं जीवः अत्र उपास्यः न भवति। कुतः? स तु सुखदुःखादिभिः पिहितः, सुखदुःखादि अतीतः एव उपास्यो भवति। सुखदुःखादिभ्यां सुखदुःखादिभिः पूर्णरूपेण पिहितः यो भवति, विहितः सहितः यो भवति, सः उपास्यो न भवति। अतः स्पष्टयति सुखदुःख शतसमाकुलः अयं जीवः, सः उपास्यः न, सः जीवः आत्मा नोपास्यः भवितुमर्हति। कुतः? कर्म नियन्त्रितश्चायं न प्रभवति स्वतो द्रष्टुं श्रोतुं वक्तुं वा। कुतः चेत् अयं कर्मभिः बन्धितः, अतः स्वतः द्रष्टुं न शक्नोति, स्वतः श्रोतुं न शक्नोति, स्वतः आस्वादनमपि कर्तुं न शक्नोति। यस्य कस्यापि पूर्णसहायः अपेक्षितः, पूर्णप्रेरणा पूर्णयोजना अपेक्षिता, अन्यथा तु एषः द्रष्टुमेव न शक्नोति। तथा स्पष्टयति यत् स्वतो द्रष्टुं श्रोतुं वक्तुं वा न प्रभवति। कुतः? अयं कर्म नियन्त्रितः। दृष्टिः दर्शनादिलक्षणात् द्रष्टुरस्य धर्मः इति सुतरान्न तथा दृष्टिः द्रष्टा, यस्य दृष्टिः स्वरूपं स्वभावः सः द्रष्टा। दृष्टिः अस्य धर्मः न भवितुमर्हति। दृष्टिः परमपुरुषस्य धर्मः, न तो अस्माकं धर्मः। वयम् अस्माकमिति भावयामः, परन्तु अस्माकं नायं धर्मः। चक्षुरादीनि तु द्रष्टुर्दृष्टौ द्वाराणि केवलम् अस्ति खलु। द्रष्टा तु चक्षुरेव खलु भवेत् न, इदं तु केवलं द्वारं। द्रष्टा तु एषः आत्मा, विज्ञानात्मा। विज्ञानात्मापि न, अपि तु तस्यापि प्रेरकः अपरः अस्ति स एव। अतः स्पष्टयति दृष्टिश्च दर्शनादिलक्षणात् द्रष्टुः अस्य धर्मः इति सुतरान्न तथा। कुतः? चक्षुरादीनि द्रष्टुः दृष्टौ, द्रष्टुः दर्शने केवलं द्वाराणि, अन्यान्यानि च इति नात्र आत्मता। अन्यान्यानि च यानि यानि वर्तन्ते तानि सर्वाण्यपि सहकाराण्येव भवन्ति, आत्मा तु न भवति इत्यर्थः। नात्र आत्मता, अत्र इन्द्रिये आत्मता न भवति। तत् द्रष्टुः अस्य दृष्टौ यः साधकतमं तत् करणं। करणं नाम किं? साधकतमं करणं। साधकतमं नाम किम्? अतिशायितं साधकं साधकतमम् इति खलु उच्यते तत्र वृत्तौ व्याकरणे। अतः अतिशायितं साधनम्। अतः दृष्टिः यदस्ति तत् साधनमेव, दृष्टिरेव आत्मा न। येन एव एकेन अयं सर्वो द्रष्टा पश्यति, येन एकेन अनेन दर्शनेन चक्षुषा अयं दृष्टा जीवः विज्ञानात्मा किं पश्यति? सर्वं पश्यति। येन एव एकेन अयं सर्वः श्रोता शृणोति, येन एव एकेन अयं श्रोता जीवः विज्ञानात्मा शृणोति, येन एव एकेन अयं सर्वः घ्राता जिघ्रति। अयं सर्वो घ्राता जिघ्रति।
घ्राता भूत्वा सर्वस्यापि आघ्राणं करोति। येन एव एकेन सर्वो व्याकर्ता, व्याकरणं कर्तुं, व्याकर्ता चेत् वक्तुं शक्तः, व्यवहारकर्ता भूत्वा वाचं व्याकरोति। येन एव एकेन सर्वो रसयिता, रसनकरणकर्ता, आस्वादनकर्ता अयं स्वादु च अस्वादु च विजानाति। स सर्वस्य आत्मा चक्षुषश्चक्षुः श्रोत्रस्य नवकोऽर्थः श्रोत्रस्यापि श्रोत्रं चक्षुषापि चक्षुः मनसहापि मनः वाचेन्द्रियस्य वागिन्द्रियस्यापि वाग्रूपेण नाम तस्यापि वाक् सामर्थ्यप्रदायकरूपेण चक्षुरिन्द्रियस्यापि दर्शनसामर्थ्यप्रदायकत्वेन रूपेण विद्यमानः कः? श्रोत्रस्य श्रोत्रं वाचोः वाक् समुपास्यः यो वर्तते सः आत्मा। श्रूयते च अन्यत्र येन रूपं रसं गन्धं शब्दान् स्पर्शांश्च मैथुनान् एतेनैव विजानाति। कठोपनिषदि एतेनैव विजानाति, केन? येन रूपं येन दर्शनं करोति तेनैव ज्ञानमपि प्राप्नोति। ज्ञानं कस्मात् भवति इति चेत् येन पश्यति तेन ज्ञानं भवति। कः पश्यति? अयं पश्यति, अतः तस्मादेव ज्ञानं भवति। अयं कस्मात् पश्यति तर्हि? आत्मनः परस्तात् पश्यति। आत्मा इति चेत् विज्ञानो वा विज्ञानात्मा वा जीवो वा इति चेत् न, जीवस्यापि अन्तर्यामिरूपेण विद्यमानः परमात्मा तस्मादेव पश्यति। अतः तस्मादेव एषः विजानाति इति अन्यत्रापि स्पष्टरूपेण श्रूयते। यथा श्रोत्रस्य श्रोत्रं चक्षुषश्चक्षुः इत्युक्तं तद्वदेव अपरमपि वचनं येन रूपं गन्धम् इत्यादिकं पश्यति सः इत्यर्थः इति। यद्यपि चक्षुरादीनि अननुगतानि अथापि हृदयमेकमनुगतं तेनैव पश्यति। चक्षुरादीनि अननुगतानि, चक्षुषा एव पश्यति, चक्षुषा एव शृणोति, चक्षुषा एव गन्धान् आजिघ्रति इति वक्तुं न शक्यते। श्रवणं श्रोत्रेण, दर्शनं चक्षुषा, आघ्राणं घ्राणेन, रसनं रसनेन्द्रियेण जिह्वया, स्पर्शनं त्वगिन्द्रियेण इत्येवं रूपेण तत्र तु भिन्नं भिन्नमेव भवति, समानं तु नास्ति, अनुगतं नास्ति। परन्तु अनुगतम् एकमस्ति, मनः। मनः प्रेरणया एव चक्षुरपि पश्यति, मनः प्रेरणया एव श्रोत्रेन्द्रियं शृणोति, मनः प्रेरणया एव घ्राणेन्द्रियं जिघ्रति। अतः तत् सर्वत्रापि समानरूपेण तु मनः आयाति। अतः स्पष्टयन्ति मनोरूपं यत् हृदयं वर्तते तत्तु एकं सर्वत्रापि अनुगतं, तेनैव पश्यति, तेनैव शृणोति, तेनैव जिघ्रति, तेनैव वदति। अतः हृदयं समानरूपेण मनोरूपेण विद्यमानं यत् चित्तम् अस्ति तत्तु सर्वत्रापि पश्यति, शृणोति इति वक्तुं शक्यते। अन्यम् अनुगतमपि दर्शनादौ द्वारं भवति, तदेतत् हृदयम्। एकमेव द्वारं नास्ति, अपरं हृदयं तत्। तत् अननुगतं द्वारं चक्षुरादिकं, हृदयं तु अनुगतं द्वारं, तावदेव। अथ एतन्मनः अनुमननसाधनम् इन्द्रियं तु न, हृदयं विना अन्यदपि अस्ति खलु, तदेव मनः इत्युच्यते। तन्मनः भवति वा? पश्यन्तु, लोकेपि व्यवहारे अस्ति, बोलते भी हैं। आप हृदय से बोलते हैं ना, ए भाई हृदय से देखो, पक्का करो, कल दूसरा नहीं दिखाएंगे, अभी नक्की करो। ये नक्की नहीं है तो ही आगे जाना है, हृदय से पहले देखो।
कन्यादर्शनादिकं कुर्वन्ति खलु तदानीं वदन्तु भवतां चित्तं स्पष्टं खलु वस्तुतः तदपि हृदयम् एकं द्वारमेव और उसके भी पीछे एक द्वार है वो है मन मनः प्रेरणया स्वहृदयेन पश्यति मनः प्रेरणया स्वहृदयेन शृणोति यदा हृदयेन शृणोति तदानीं वदति आभा आज बहुत आनंद हो किमर्थं मेरा हृदय के लिए तो बहुत आप्यायमान हो इतना अच्छा संगीत तदानीं हृदयमपि एकं द्वारमेव हृदयमपि एकं द्वारं चित्तम् इत्येवं रूपेण उच्यमानं तत्पूर्वं मनः इत्येवं रूपेण अन्तःकरणमस्ति तदपि एकं द्वारं एतानि इन्द्रियाण्यपि द्वाराणि इन्द्रियाणि अननुगतानि द्वाराणि हृदयम् एवं मनः अनुगतं द्वारं सर्वेषां कृते समानं द्वारं सभी एक द्वार से आके बाद में सब अलग अलग द्वार में चले जाए है ना सभी अलग अलग द्वार से अंदर आके एक द्वार में अंदर पहुंचे तो ही ये ग्रहण कर पाएगा अतः तान्यपि अनुगतानि द्वाराणि इंद्रियादीनि तो अननुगतानि द्वाराणि अथ ये तन्मनस्तु मनन साधनम् इन्द्रियन्तु तत् दर्शनादौ चक्षुरादिवत् असाधारणं द्वारं पश्यन्तु हृदयमपि द्वारं मनः अपि द्वारं हृदयम् असाधारणं द्वारं न परन्तु मनः असाधारणं द्वारं मनः विना द्रष्टुमपि न शक्नोति यतोहि मनः प्रेरयति एव शक्नोति हृदयं कदाचित् द्वारं भवति कदाचित् द्वारं न भवति मैंने देखा परंतु हृदय से नहीं देखा दूसरी बार चलो देख लें याद नहीं आ रहा है अथवा मन नहीं लग रहा है मुझे अच्छा मन नहीं लगा है मुझे अच्छा है परंतु हृदय से स्वीकार्य नहीं होता चित्तेन अहम न स्वीकरोमि परंतु मनसा अहम दृष्टवान् मनः प्रेरणया इंद्रियं योजितवान् अतः दर्शनम् अभूत् परंतु हृदयं तत्र न मिलितं नाम हृदयरूपद्वारं तत्र स्पष्टरूपेण नाभूत् तदानीं कोऽर्थः इन्द्रियमपि द्वारं मनः अपि द्वारं हृदयमपि द्वारं परन्तु हृदयं मनः उभयमपि अनुगतं द्वारं परन्तु हृदयं कदाचित् भवति कदाचित् न भवति मनः तु सर्वदा भवति नियमेन अनुगतं द्वारं मनः नियमेन अनुगतं द्वारं हृदयं नास्ति इन्द्रियाणि तु अननुगतानि द्वाराणि अतः एतत् केवलं द्वारमेव भवति इन्द्रियं न पश्यति अन्तरिन्द्रियं मनः अपि न पश्यति अन्तः विद्यमानं चित्तं हृदयमपि न पश्यति तर्हि अन्यः कः पश्यति विचारं करोतु इति विचारमुखेनैव दर्शयति पश्यन्तु येनैव एकेन अयं सर्वो द्रष्टा पश्यति येनैव एकेन अयं सर्वः श्रोता शृणोति येनैव एकेन अयं सर्वो घ्राता जिघ्रति गन्धान् येनैव एकेन सर्वो व्याकर्ता वाचं व्याकरोति येनैव एकेन सर्वे स्वादु च तन्नास्ति अग्रिम एतन्मनस्तु मननसाधनमिन्द्रियन्तु तत् दर्शनादौ चक्षुरादिवत् असाधारणं द्वारमात्रं तु तत् करणसाजात्यमेव यथा मनः वर्तते तद्वदेव तदपि करणसाजात्यमेव तत् इन्द्रियाणि वदेव तत् यानेव इतरेभ्यो विशेषः चक्षुरादिषु प्रविशतो द्रष्टुः प्रथमं द्वारम् अनुगतमिति चक्षुरादिप्रवेशं प्राप्नोति तत्पूर्वं विद्यमानं एतत् नियमेन अनुगतं द्वारं किमिति चेत् मनः सर्वतः समतिशायितं दर्शनादिसाधनं तु अन्यदेव अस्मात् यन्मनसो मनः अतः हृदयात्
अन्यदेव एकं वर्तते साधनम् अनुगतम् असाधारणं साधनम् अतिशायितं साधनम् अनुगतं साधनं तत्तु मनः एव। अतः तस्मात् अन्यदेव अस्मात् यत् मनसो मनः यद्वा एतदेव असाधारणं हृदयं मनः इति तदप्येनदेव यश्चक्षुषा चक्षुरादीनां चक्षुरादितया दर्शने साधकतमतया उक्तः एतदात्मकमेव येन वा पश्यति इत्यस्य एवं वा भावः येन वा पश्यति इत्यस्ति खलु यश्चक्षुरादिना चक्षुरादितया दर्शने साधकतमतया उक्तं चक्षुरादिना पश्यति चक्षुरादिकमपि साधकतमं कथम् इति चेत् श्रोत्रादिकं न पश्यति एतदेव पश्यति अतः एतदपि साधकतममेव एवं साधकतमं मनः अपि परन्तु मनः अनुगतं साधकतमं चक्षुरादिकं तु अननुगतं साधकतमं हृदयमपि साधकतमं परन्तु तत् द्वारम् अनियतं साधकतमम् अतः एतेभ्यः स्वतः परस्परं भेदं दर्शयति यत् येन वा पश्यति इत्यस्य एवं वा भावः एवं वा तस्य अभिप्रायः अस्मिन् शरीरे किम् अस्मिन् शरीरे ये प्राणाः चक्षुरादयः यश्च मुख्यः प्राणश्च न ते भवन्त्यात्मानः अस्तु तर्हि एतेभ्यः अन्यः अपि एकः प्राणः अस्ति सः प्राणः यो वर्तते मुख्यप्राणः सः अत्र अनुधावनम् अन्तः करोति चेदेव खलु एषः पश्यति अन्यथा न द्रष्टुं शक्नोति अतः एतेभ्यः अन्यः कश्चित् इति चेत् कः प्राणः भवेत् अस्मिन् शरीरे ये प्राणाः चक्षुरादयश्च ये प्राणाः चक्षुरादयः चेत् प्राणशब्देन इन्द्रियाणि अत्र यश्च मुख्यः प्राणः इति चेत् मुख्यः प्राणः एतेषां सर्वेषां कृते सामर्थ्यप्रदाता कः श्वासोच्छ्वासरूपेण विद्यमानः मुख्यः प्राणः न ते भवन्त्यात्मानः सः मुख्यः प्राणः अपि आत्मा न भवति इन्द्रियाण्यपि आत्मा न भवति कुतः एते जडाः न चेतनाः एते न ते भवन्त्यात्मानः जडाह्येते इति स्यात् जडाह्येते द्वावात्मानौ तु हृदयं गुहां प्रविष्टौ द्वौ आत्मानौ स्तः कौ तौ द्वौ जीवपरमात्मानौ कुत्र स्तः हृदयगुहायां स्तः तौ द्वावपि प्रविष्टौ कथं ज्ञायते श्रुतिर्वक्ति अनेन जीवेन आत्मना अनुप्रविश्य नामरूपे व्याकरवाणी इति परमात्मा स्वयं वक्ति श्रुतौ एतत् हृदयं गुहां प्रविष्टौ तत्र एकः क्षेत्रज्ञः जीवः स एव द्रष्टा श्रोता घ्राता रसयिता विज्ञानात्मा अपरस्तु आत्मा तस्य आत्मनोऽप्यात्मा कः सः सर्वज्ञः सर्वशक्तिः सर्वान्तरः देखो जीवः तस्य शरीरस्य कृते एव आत्मा तत्र जीवः एष एव नास्ति अन्यः अस्ति एषः अननुगतः स तु परमात्मा सर्वज्ञः सर्वशक्तः सर्वत्रापि अनुगतरूपेण वर्तते अतः एषः अनुगतः आत्मा परमात्मा अत एव सः सर्वान्तरात्मा एते तत्र सः सर्वान्तरात्मा तत्र द्रष्टा इति प्रसिद्धोऽपि एषः येन आत्मना अधिष्ठितः पश्यति तदानीं किम् अभिप्रायः एषः जीवः पश्यति इति चेत् येन परमात्मना अधिष्ठितः पश्यति येन परमात्मना अधिष्ठितः शृणोति येन परमात्मना अधिष्ठितः
चिन्तयति येन परमात्मना अधिष्ठितः स्पृशति। अतः अधिष्ठानविषयिकः सः प्रश्नः। अतः स्पष्टयति अत्र यत् पश्यति, शृणोति, जिघ्रति, द्रष्टुं श्रोतुम् आघ्रातुं च प्रभवति इत्येतत् सोऽयमन्तरात्मा यो वर्तते। अन्तरात्मा नाम आत्मनः विज्ञानात्मनः अपि आत्मा। विज्ञानात्मा इति चेत् जीवः, जीवस्यापि आत्मरूपेण विद्यमानः सः अत्र उपास्यः। यत् कं वयम् उपास्महे इति चेत् न इन्द्रियस्य उपासनं, न हृदयस्य चित्तस्य उपासनं, नैव मनसः करणस्य अन्तःकरणस्य अनुगतस्य तस्य विचिन्तनं, नापि एतेषां सर्वेषां च यः मुख्यप्राणः धारकः तस्य उपासनमपि न वयं कुर्मः। नापि च विज्ञानात्मा जीवः तस्य उपासनं कुर्मः। अपि तु विज्ञानात्मनः अपि योऽयमात्मा सर्वज्ञः सर्वान्तरात्मा परमात्मा तस्यैव वयम् उपास्महे। है न? अतः स्पष्टयति कतरः कोऽयमात्मेति वयम् उपास्महे। कतरः स आत्मा इति चेत् सः आत्मा परमात्मा इत्येवं रूपेण दर्शयति। अतः स्पष्टयति द्रष्टृत्वं मुख्यं द्रष्टृत्वं परमात्मन्येव ज्ञापितं भवति। कुतः अदृष्टो द्रष्टा अश्रुतश्रोता सोऽयमन्तरात्मा। अयमन्तरात्मा द्रष्टा। वस्तुतः न पश्यति परन्तु द्रष्टा स एव। पश्यति कः? विज्ञानात्मा जीवः, परन्तु अनेन अधिष्ठितः एव सः पश्यति, नियमेन अधिष्ठितः एव पश्यति। अतः अदृष्टः सः द्रष्टा भवति, अस्पृष्टः सः स्पृष्टा भवति, अश्रुतः सः श्रोता भवति। हमारा प्रयोग में भी है, कभी कभी बोलते भी हैं। हम कहाँ कर सकते हैं? हम तो उनके आदेश से कर रहे हैं, हम तो केवल निमित्त हैं। करते कौन है? वो है। बोलते हैं स्वामी करे छे એવું કહીએ તમે અમે, તો यहाँ का अधिष्ठाता यो હોય सः करोति। एवम् अत्रापि अयं न करोति। अत्र अस्ति जीवः, आगतः अस्मिन् जीवः कर्मानुगुणत्वेन रूपेण, परन्तु सः न करोति। परन्तु अस्य जीवस्यापि अयम् अधिष्ठाता सः करोति, सः पश्यति, सः जिघ्रति, सः शृणोति। न श्रोता तथापि सः श्रोता, न स्पृष्टा तथापि सः एव स्पृष्टा। यतोहि तदधिष्ठितः एव स्पृशति। एष द्रष्टा हृदयेन मनसा च एकीभूतेन चक्षुषा पश्यति। हृदयेन मनसा एकीभूतः पश्यति। श्रोत्रेण शृणोति, वाचा वदति, लोकतः गम्यते नाम। वदति इति लोकतोपि गम्यते नाम, लोकव्यवहारेणापि अस्माभिः गम्यते अवगम्यते। अथापि एतत् हृदयं मनश्च यदचकारात् यदुभय तदुभय अधिष्ठितं बाह्यं चक्षुरादि गृह्यते। चकार यद् हृदयं मनश्च, हृदयमपि न मनः अपि न, एवञ्च चकारेण इन्द्रियादीनि अपि न, अपि तु किं सः। अतः दृष्टे स्पश्यति बाह्यं चक्षुरादि गृह्यते। तदेतत् सर्वम् एतदेव एतदात्मकमेव। एतत् सर्वमपि बहिरिन्द्रियाणि अन्तरिन्द्रियं हृदयं रूपेण विद्यमानं चित्तम् एवञ्च मनः एवञ्च मुख्यप्राणः, एतत् सर्वमपि तदात्मकमेव परमात्मकमेव तदधिष्ठितमेव। करणस्याप्यन्तरात्मतया करणं तदेव भवति। करणस्यापि अन्तःकरणं तदेव। यद्यपि अन्तःकरणं मनः, तस्यापि अन्तःकरणं किं? यत् आत्मा इत्यर्थः। इति
करणमपि मुख्यं तदेव श्रूयते च अत एव चक्षुषश्चक्षुः श्रोत्रस्य श्रोत्रं मनसो मनसः यदेतद् हृदयं मनश्च एतत् इत्यादिना यत् उपपादितं तदेव तदर्शयति इत्यर्थः। यथा केनोपनिषदि उपपाद्यते तथैव अस्माभिः अत्र तदधिष्ठितः एव शृणोति तदधिष्ठितः एव पश्यति इत्यादिना अवगन्तव्यम् इत्यभिप्रायेण प्रोक्तम्। एवञ्च कोऽयमात्मेति वयमुपास्महे कतरः आत्मा येन वा रूपं पश्यति येन वा शब्दं शृणोति येन वा गन्धान् जिघ्रति येन वा